चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतीतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यात्मान् श्रेयोऽधि ज्ञानाभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागात् च क्रियानन्तरम् द्वेष्टा सर्वभूतानां करुण एव च निर्ममो निरहङ्कारः समत्वलक्ष्मी सन्तुष्टः सततं योगी दृढनिश्चयः मय्यर्पितमनो बुद्धिः मद्भक्तः मे प्रियः यस्मान्नो विदते लोको लोकान्नो विदते च यः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतोऽव्ययः सर्वारम्भपरित्यागी तस्य मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् स मे प्रियः समशस्त्रौ च मित्रे च रक्तामानापमानयोः शीतोष्णस्वदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् मन्येतस्थिरमतिः भक्तिमान् मे प्रियो नरः हेतुधर्म्यामृतमिदं प्रोक्तं पर्युपासते श्रद्धदानात् परमात्तास्तेऽतीव मे ब्रह्मविद्यायां श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीगुरुचरणारविन्दाभ्यां भ्यां नमः गुड